श्री बालामुक्तावलिस्तोत्रम् बालार्ककोटिरुचिरां कोटिब्रह्माण्डभूषितां कन्दर्पकोटिलावण्यां बालां वन्दे शिवप्रियां वह्निकोटिप्रभां सूक्ष्मां कोटिकोटिसहेलिनीं वरदां रक्तवर्णां च बालां वन्दे सनातनीम् ज्ञानरत्नाकराम् भीमाम् परब्रह्मावतारिणीम् पञ्चप्रेतासनगताम् बालाम् वन्दे गुहाशयाम् पराप्रसादमुद्निस्ताम् पवित्राम् पात्रधारिणीम् पशुपाशच्छिदाम् तीक्ष्णाम् बालाम् वन्दे शिवासनाम् गिरिजां गिरिमध्यस्थाम् गीरूपाम् ज्ञानदायिनी गुह्यतत्त्वपरां चाद्याम् बालां वन्दे पुरातनी बौद्धकोटिसुसौन्दर्याम् चन्द्रकोटिसुशीतलाम् आशावासां परां देवीं वन्दे बालाम् कपर्दिनीम् सृष्टिस्थित्यन्तकारिणीं त्रिगुणात्मकरूपिणीं कालाग्रसनसामर्थ्यां बालां वन्दे फलप्रदाम् यज्ञनाशीं यज्ञदेहां यज्ञकर्मशुभप्रदां जीवात्मविश्वजननीं बालां वन्दे परात्पराम् इत्येतत्परमरम् गुह्यम् नाम्ना मुक्तावळीस्तवम् ये पठन्ति महेशानि फलम् वक्तुम् न शक्यते गुह्याद्गुह्यतरम् गुह्यम् महागुह्यम् वरानने धनं विद्याम् लभते कन्यां मोक्षार्थि कन्याम् मोक्षार्थिमोक्षमाप्नुयात् बहुनाप्रिमुक्तेन चिन्तामणिरिवापरम् गोपनीयं प्रयत्नेन गोपनीयं न संशयः अन्येभ्यो नैव दातव्यम् किमन्यच्छ्रोतुमिच्छसि इति श्रीविष्णुयामले श्रीबालामुक्तावळीस्तोत्रम्